श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ षोडशोऽध्यायः। மூன்றாவது ஸ்கந்தம் 16வது அத்தியாயம். ஜெய விஜயர்கள் ஸ்ரீவைகுண்டத்தை நீத்தல். ब्रह्मोवाच इति तद्गृणतां तेषां मुनीनां योगधर्मिणां प्रदिनन्द्य जगादेतं विकुण्ठनिलयो विभुः। श्रीभगवानुवाच एतौ तौ पार्षदौ मह्यं जयो विजय एव च कदर्थीकृत्य मां यद्वो बह्वक्रादाम् अधिक्रमम् यस्त्वेदयो धृतो दण्डो भवद्भिर्माम् अनुव्रतैः स एवानुमतोऽस्माभिर्मुनयो देवहेलनात् तद्वः प्रसादयां यद्य ब्रह्मदैवं परं हि मे तद्धीत्यात्मकृतं मन्ये यत्स्वबुम्भिरसत्कृताः यन्नामानि च गृह्णाति लोको भृत्ये कृतागसि सोऽसाधुवादस्तत्कीर्तिं हन्ति त्वचमिवामयः यस्यामृतामलयशश्रवणावगाहः सद्यः पुनाति जगताश्वपचाद्विकुण्ठः सोऽहं भवद्भ्य उपलब्धसुतीर्थकीर्तेश्चिन्त्यां स्वबाहुमपि वः प्रतिकूलवृत्तिम् यत्सेवया चरणपद्मपवित्ररेणुं सद्यक्षताखिलमलं प्रतिलब्धशीलं न श्रीर्विरक्तमपि मां विजहाति यस्याः प्रेक्षालवार्तयितरे नियमान् वहन्ति नाहं तदात्मीयजमानहविर्विदानेश्चोदद्गृदप्लुतमदन्हुतभुङ्मुखेन यद्ब्राह्मणस्य मुखतश्चरतोऽनुगासं तुष्टस्य मय्यवहितैर्निजकर्मपाकैः येषां बिभर्मि अहमकण्ठविकुण्ठयोग मायाविभूतिरमलाङ्घ्रिरजः किरीटैः विप्रांस्तु को न विषहेत यदर्हणाम्भः सद्यः पुनाति सह चन्द्रललामलोकान् ये मे तनोद्विजवरान् दुहतीर्मधीया भूतान्यलब्धशरणानि च भेदबुद्ध्या द्रक्ष्यन्त्यगक्षददृशो ह्यहि मन्यवस्तान् हृत्रारुषा मम कुशन्त्यधिदण्डनेतुः ये ब्राह्मणान् मयि धिया क्षिपतोर्चयन्तस्तुष्यधृतस्मितसुतोक्षितपद्मवक्त्राः वाण्यानुरागकलयात्मजवत् गृह्णन्तः सम्बोधयन्त्यहमिवाह उपाहृतस्तैः तन्मे स्वभर्तुः अवसायमलक्ष्यमानौ युष्मद्व्यतिक्रमगतिं प्रतिपद्य सद्यः भूयो ममान्तिकमितां तदनुग्रहो मे यत्कल्पतामचिरतो भृतयोर्विवासः ब्रह्मोवाच अत तस्योषतीं देवीं ऋषिकुल्यां सरस्वतीं नास्वाद्यमन्युदष्टानां तेषाम् आत्माप्यतृप्यत सतीं व्यादाय शृण्वन्तो लघ्वीं गुर्वथ गह्वरां विगाह्यागाधगम्भीरां न विदुस्तच्चिकीर्षितं ते योगमायया आरब्ध पारमेष्ट्यमहोदयं
प्रोचुः प्राञ्जलयो विप्राः प्रहृष्टाक्षुभितत्वचः। ऋषयः ऊचुः न वयं भगवन् विद्मस्तव देव चिकीर्षितं कृतो मे अनुग्रहश्चेति यदध्यक्षः प्रभाषसे। ब्रह्मणस्य परं दैवं ब्राह्मणा किल ते प्रभो विप्राणां देवदेवानां भगवान् आत्मदैवतम्। त्वत्तः सनातनो धर्मो रक्ष्यते तनुभिस्तव धर्मस्य परमो गुह्यो निर्विकारो भवान् मतः तरन्ति ह्यञ्जसा मृत्युं निवृत्ता यदनुग्रहात्। योगिनः स भवान् किं स्वित् अनुगृह्येत यत्परैः यं वै विभूतिः उभयाति अनुवेलमन्यैः अर्थार्थिभिः स्वशिरसा धृतपादरेणुः धन्यार्पिताङ्घ्रितुलसीनवधामधाम्नो लोकं मधुव्रतपतेरिव कामयाना यस्तां विविक्तचरतैरनुवर्तमाना नाद्याद्रियत्परमभागवतप्रसङ्गः सत्वं द्विजानुपतपुण्यरजः पुनीतः श्रीवत्सलक्ष्मकिमगा भगभाजनस्त्वं धर्मस्य ते भगवतस्त्रियुगत्रिभिस्वैः पद्भिश्चराचरमिदं द्विजदेवतार्थं नूनं भृतं तदभिघातिरजस्तमश्च सत्त्वेन नो वरदया तनुवानिरस्य न त्वं द्विजोत्तमकुलं यदिहात्मगोपं गोप्ता वृषस्वर्हणेन ससूनृतेन तर्ह्येव नङ्क्ष्यति शिवस्तव देवपन्था लोको ग्रहीष्यदृषभस्य हि तत्प्रमाणम्। तत्तेन भीष्टमिव सत्त्वनिधेर्विदित्सोः क्षेमं जनाय निजशक्तिभिरुद्धृतारेः नैतावतात्र्यधिपतेर्भत विश्वभर्तुस्तेजः क्षतं त्ववनतस्य सते विनोदः यं वानयोर्धममधीश भवान् विधत्ते वृत्तिं नु वा तदनु मन्महि निर्व्यलीकम् अस्मासु वाय उचितो ध्रियतां स दण्डो येनागसौ वयमयुङ्क्ष्महि किल्बिषेण। श्रीभगवानुवाच एतौ सुरेतरगतिं प्रतिपद्य सद्यः संरम्भसंवृतसमाद्यनुपद्ययोगौ भूयः सकाशमुपयास्यत आशु यो वः शापो मयैव निमितस्तदवैत विप्राः। ब्रह्मोवाच अत ते मुनयो दृष्ट्वा नयनानन्दभाजनं वैकुण्ठं तद् अधिष्ठानं विकुण्ठं च स्वयं प्रभं भगवन्तं परिक्रम्य प्रणिपत्यानुमान्य च प्रतिजग्मुः प्रमुदिताः शंसन्तो वैष्णवीं श्रियं भगवाननुगावाह यातं मा भैष्टमस्तुषं ब्रह्मतेजः समर्थोऽपि हन्तुं नेचे मतं तु मे एतत्पुरैव निर्दिष्टं रमया क्रुद्धया यदा पुरापवारिता द्वारी विशन्ति मय्युपारते मयि संरम्भयोगेन निस्तीर्य ब्रह्महेलनं प्रत्येष्यदं निकाशं मे कालेनाल्पीयसा पुनः। द्वास्तौ आदिश्य भगवान् विमानश्रेणिभूषणं सर्वातिशयया लक्ष्म्या जुष्टं स्वं धिष्ण्यमाविशत्
तौ तु कीर्वाणऋषभौ दुस्तराद्हरिलोकतः हतश्रियौ ब्रह्मशापात् अभूतां विगतस्मयौ तथा विकुण्ठदिशना तयोर्निपदमानयोः हाहाकारो महानासीद्विमानगृहेषु पुत्रकाः तावेव ह्यधुना प्राप्तौ पार्षदप्रवरौ हरेः दिर्जेर्जठरनिर्विष्टं काश्यपं तेज उल्बनं तयोरसुरयोरद्य तेजसा यमयोर्हि वः आक्षिप्तं तेज एतर्हि भगवांस्तद्विदित्सति विश्वस्य यस्थितिलयोद्भवहेतुराद्यो योगेश्वरैरपि दुरत्यययोगमायः क्षेमं विदास्यति स नो भगवान् स्त्र्यधीशस्तत्रास्मदीयविमृशेन ह्यानिहार्थः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे षोडशोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।